ஆதிசங்கரர் அருளிய ஸ்ரீ விஷ்ணு புஜங்க பிரயாத்த ஸ்தோத்திரம். சிதம்சம் விபும் நிர்மலம் நிர்விகல்பம் நிரீகம் நிராகாரமோங்காரகம்யம் குணாதீதமவ்யக்தமேகம் துரியம் பரம் பிரம்மயம் வேத தஸ்மை நமஸ்தே. விசுத்தம் சிவம் சாந்தமாத்யந்தசூன்யம் ஜகஜ்ஜீவனம் ஜோதிரானந்தரூபம் அதிக்தேசகாலவ்யவச்சேதனீயம் த்ரயீ வக்தியம் வேத தஸ்மை நமஸ்தே. மகாயோகபீட்டே பரிப்ராஜமானே தரண்யாதிதத்வாத்மகே சக்தியுக்தே குணாகஸ்கரே வஹ்னிபிம்பார்த்தமத்யே சமாசீனமோங்கர்ணிகேஷ்டாக்ஷராப்ஜே समानोदितानेकसूर्येन्दुकोटि प्रभापूरतुल्यद्युतिं दुर्निरीक्षं न शीतं न चोष्णं सुवर्णावदात प्रसन्नं सदानन्द संवित्स्वरूपं सुनासापुटं सुन्दरभ्रूललाटं किरीटोचिता कुञ्चितस्निग्धकेशं स्फुरत्पुण्डरीकाभिरामायताक्षं समुत्फुल्लरत्नप्रसूनावतंसं लसत्कुण्डलामृष्टगण्डस्थलान्तं जपारागचोराधरं चारुहासम् अलिव्याकुलमौलिमन्दारमालं महोरस्फुरत्कौस्तुभोदारहारम् सुरत्नाङ्गदैरन्वितं बाहुदण्डैश्चतुर्भिश्चलत्कङ्कणालङ्कृताग्रैः उदारोदरालङ्कृतं पीतवस्त्रं पदद्वन्द्वनिर्धूतपद्माभिरामम् स्वभक्तेषु सन्दर्शिताकारमेवं सदा भावयन् सन्निरुद्धेन्द्रियाश्वः दुरापं नरो याति संसारपारं परस्मै परेभ्योऽपि तस्मै नमस्ते। श्रिया शातकुम्भद्युतिस्निग्धकान्त्या धरण्या च दूर्वादलश्यामलाङ्ग्या कळत्रद्वयेनामुना तोषिताय त्रिलोकी गृहस्थाय विष्णो नमस्ते। शरीरं कळत्रं सुतं बन्धुवर्गं वयस्यं धनं सद्मभृत्यं भुवं च समस्तं परित्यज्य हा कष्टमेको गमिष्यामि दुःखेन दूरं किलाहं जरेयं पिशाचीव हा जीवतो मे वसामक्तिरक्तं च मांसं बलं च अहो देव सीदामि दीनानुकम्पिन् किमद्यापि हन्त त्वयोदासितव्यम्। कफव्याहतोष्णोल्बणश्वासवेगव्यथा विस्फुरत् सर्वमर्मास्ति बन्धां विचिन्त्याहमन्त्यामसङ्ख्यामवस्थां बिभेमि प्रभो किं करोमि प्रसीद। लपन्नच्युतानन्त गोविन्द विष्णो मुरारे हरे नाथ नारायणेति यथानुस्मरिष्यामि भक्त्या भवन्तं तथा मे दयाशील देव प्रसीद। भुजङ्गप्रयातं पठेद्यस्तु भक्त्या समादाय चित्ते भवन्तं मुरारे समोहं विहायाशु युष्मत्प्रसादात् समाश्रित्य योगं व्रजत्यच्युतं त्वाम्। इति श्रीमत्परमहंस परिव्राजकाचार्यस्य श्रीगोविन्द भगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्कर भगवतः कृतौ श्रीविष्णुभुजङ्गप्रयातस्तोत्रं सम्पूर्णं। श्रीगुरुभ्यो नमः। ஹரிஹி ஓம். இந்த நன்னாளில் நாம் கூரேசர் இயற்றிய நாராயண அஷ்டகம் பாராயணம் செய்து பலன் பெறுவோம். இதை சொல்லும் சொல்வதால் மனக்கவலை, சத்ருபயம், கடன் முதலிய எப்பேற்பட்ட கஷ்டங்களும் நீங்கி சகல ஐஸ்வர்யங்களும் கிடைக்கும் அப்படின்னு இந்த ஸ்தோத்திரத்தோட பலஸ்ருதி சொல்றது. நம்ம ஸ்தோத்திரத்தை பார்க்கலாம். நாராயண அஷ்டகம். வாத்சல்யாதபய பிரதான சமயாதார்த்தார்த்தி நிர்வாபணாத் ஔதார்யாதக சோஷணாத கணித ஸ்ரேயः பத பிராபணாத் சேவ்ய ஸ்ரீபதிரேக ஏவ ஜகதாம் ஏதே பவன் சாக்ஷினः பிரஹ்லாதश्च விபீஷணश्च கரிராட் பாஞ்சால்யகல்யா த்ருவः பிரஹ்லாதாஸ்தி யதீஸ்வரோ வத ஹரிः சர்வத்ர மே தர்ஷய ஸ்தம்பே சைவமிதி ப்ருவன் தமசுரம் தத்ராவிராசீதரிஹி வக்ஷஸ்தஸ்ய விதாரயன் நிஜனகைர்வாத்சல்யமாபாதயன் நார்த்தத்ராணபராயணः ச பகவான் நாராயணோ மே கதிஹ. ஸ்ரீராமோத்ர விபீஷணோ யமனகோ ரக்ஷோபயாதாகதः சுக்ரீவாணய பாலயைனமதுனா பௌலஸ்த்யமேவாகதம் இத்யுக்த்வா பயமஸ்ய சர்வவிதிதம் யோ ராகவோ தத்தவான் ஆர்த்தத்ராணபராயணः ச பகவான் நாராயணோ மே கதிஹ. நக்ரக்ரஸ்தபதம் சமுத்ருதகரம் பிரம்மாதயோ போசுரா ரக்ஷந்தாமிதி தீனவாக்யகரிணம் தேவேஷ்வசக்தேஷு யः மா பைஷீரிதி தஸ்ய நக்ரஹணனே சக்ராயுத ஸ்ரீதரோ ஹ்யார்த்தத்ராணபராயணः ச பகவான் நாராயணோ மே கதிஹ. भोः कृष्णाच्युत भोः कृपालय हरे भोः पाण्डवानां सखे क्वासि क्वासि सुयोधनाद्यपहृतां भो रक्ष मातुराम् इत्युक्तोऽक्षयवस्त्रसंवृततनुर्योपालयद्रौपदीम् आर्तत्राणपरायणः स भगवान् नारायणो मे गतिः। यत्पादाब्जनकोदकं त्रिजगतां पापौघविध्वंसनं यन्नामामृतपूरकं च पिबतां संसारसन्तारकं पाषाणोऽपि यदङ्घ्रिपङ्करजसा शापान्मुनेर्मोचितो ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। पित्रा भ्रातरमुत्तमासनगतं ह्यौतानपादिर्ध्रुवो दृष्ट्वा तत्सममारुरुक्षुरधिकं मात्रावमानं गतः। यं गत्वा शरणं यदापतपसा हेमाद्रिसिंहासनं ह्यार्तत्राणपरायणः स भगवान् नारायणो मे गतिः। आर्ता विषण्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमानाः सङ्कीर्त्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु इति श्रीकूरेशस्वामि विरचितं श्रीनारायणाष्टकं सम्पूर्णं. श्रीगुरुभ्यो नमः. हरिः ओम्.